भावात्मिकापि अहमेव अभावात्मिकापि अहमेव। एका सती भगवती परमार्थतोपि संदृश्यसे बहुविधाननर्तकीव। तो सा एव भगवती चितशक्त्यात्मिका भगवती नास्तिक पंचदर्शन्याः आस्तिक खडदर्शन्याः अधिष्ठात्रीत्वेन तत्तद् भूमिकां नाटयति। अतएव प्रोक्तं विश्वदेशिकः। नो चेत् विश्वदेशिकः केवलम् आस्तिकदर्शनानामेव देशिकत्वं तस्य विमर्श ईश्वरस्य विश्वदेशिकः कोऽपि संविधि विमर्श ईश्वरः इत्युक्त्या केवलं आस्तिकदर्शनानामेव तत् स्यात् तन्न। यथा शिवेन असुराणां व्यामोहाय कापालिकशास्त्रं प्रणीतं। कापालिकशास्त्रे अदामो पिबामो महिलां रमामः सर्वविधं तत्र कापालिकं वेद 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 तत्र वेदविरुद्धम् एव आचर्यते, नग्नचर्यादिषु प्रसज्यते। किन्तु तदानीं शिवेन यत् प्रोक्तं तत् प्रमाणं न भवति। विप्लवकत्वात् शिवेन असुरान् व्यामोहयितुं यत् कापालिकशास्त्रं प्रणीतं तत् तत् यद्यपि प्रमाणं न भवति तथापि तस्य शिवस्य सर्वज्ञत्वं तत्र न व्यभिचरति। एवमेव बुद्धस्य असुराणां यज्ञादिभ्यः व्यामोहयितुं यज्ञादिभ्यः निवारयितुं यत् प्रवञ्चितं तत्र अहिंसापरकः यः शास्त्रः बौद्धधर्मः शिक्षितः तस्य प्रामाणिकत्वं वैदिकानां द्विजातीनां कृते नास्ति। तथापि विष्णोरवतारत्वं न व्यभिचरति। अवतारत्वे तत्र बाधा न समायाति। एवमेव विश्वदेशिक नास्तिक आस्तिक दर्शनीनाम् आचार्यत्वात् विश्वदेशिकत्वं विश्वगुरुः अर्थात भगवतः विश्वनाथस्य। एवं इहापि विश्वदैशिकः कोऽपि संविधि विमर्श ईश्वर नाद एष तव विश्वदैशिकः। द्विधा भवति ज्ञानसन्ततिः। एकस्तु भवति अमुकामुकस्य शिष्यः स तु अमुकस्य शिष्यः स तु अमुकस्य तस्यापि शिष्यः। एवं पूर्वमेव उक्तं स तु पूर्वेषामपि गुरुः कार्येन नवच्छेदात्। तत्र प्रथमः गुरुः ईश्वर एव भवति। तदनन्तरं भवति नादः। नादसन्ततिः भवति योगिनाम्। अथवा योगिनामेव कुले भवति धीमतां लोके दुर्लभं जन्म यदीदृशम् इति गीतासु यत् प्रोक्तं तत् द्वितीयं जन्म योगिनां प्रायशः तत्र योगिनां व्यवाय सृष्टिर्न भवति। योगिनः प्रायशः ऊर्ध्वरेतसः भवन्ति। योगिनामेव कुले नाम नादसन्ततिः। नादसन्तानरूपेण योगीषु जायते। तो यन्नादसन्ततिः नादात्मना यः जन्म भवति तत्र भवति स एव नादः विश्वदेशिकः। एक देशभाषायाम् अविवर्तते। गुरुः शब्दः चेला तस्य ध्यानं नादानुसन्धाता भवति शिष्यः। और पंचतत्त्वेषु सः पंचेभ्यः तत्त्वेभ्यः अतीतः स्वात्मानं विमृशति। और स्वयं एव अलक्ष्यः निरञ्जनः स्वयं सुसंविदाकारः स्वप्रकाशात्मना अवतिष्ठति। कः शिष्यः। गुरु भवति नादात्मनः। गुरु शब्द श्रुति चेला। तो विश्वदैशिकः संविधि विमर्श ईश्वर नाद एव भवति। नाद एष उपरि उक्तः यस्मिन् नादे सर्वाणि अकारादि वर्णाः प्रविलीयन्ते यतश्चक्रमेणैव एतेषां पुनः सृष्टिर्भवति स नादः। नाद एव गुरुः। स नाद एव नादात्मना एव नादरूपेण एव गुरुः शिष्यम् अनुगृह्णाति। अर्थात गुरुः नादरूपं बिभर्ति तेन नादेन शिष्याः उपक्रियन्ते। एवं प्रसरति नादसन्ततिः। यद् साम्प्रतम् औपनिषदमतानुगतम् आगममतं विवृण्वन् मातरं स्तौति। ग्रन्थि पंचक विभेदिनी चितिः ग्रंथि पंचक विभेदिनी चितिः पंचतार लिपि वृत्ति सूचिता पंचतार लिपि वृत्ति सूजिता ये यमं परधाम्नि ते तनु ये यमं परधाम्नि ते तनु योनि पंचकमयी निराकृतिः। योनि पंचकमयी निराकृतिः।
पंच ग्रंथिपंचकम ग्रंथिपंचकम पंचशः कृत्वा उपनिषत्सु एवं वर्तते। पांगतम वायदगम सर्वम सर्वम हवायदम पांगतेन व्याप्तम पांगतम भवति पंचाक्षरः छन्दः तत्र पंचसंख्यावपेक्षया पांगतम इति पदं प्रयुक्तम्। ग्रंथिपंचक विभेनि चिति यः चितिशक्तिः ग्रंथिपंचकं तत्र मूले वस्तुतस्तु ब्रह्मग्रंथि विष्णुग्रंथि रुद्रग्रंथि ग्रंथित्रयमेव तदनन्तरं ग्रंथिद्वयः भूयैव प्रतिचक्रे एकैका ग्रन्थिः वर्तते। ग्रंथिपंचकं विविद्यते यथवा ग्रंथिपंचकं ब्रह्मग्रंथि विष्णुग्रंथि रुद्रग्रंथि ईश्वरग्रंथि सदाशिवग्रंथि एतान् याचितिः एतान् भिन्नस्ति। पंचतारलिपिवृत्ति सूचिता पंचतारलिपि पंच प्रणवात्मा प्रणवस्य अकार उकार मकार नाद बिंदु अकार उकार मकार नादः बिंदु बिंदुः नादात् पूर्वं भवति बिंदु नाद इति क्रमेण पंचतारलिपि तारलिपि वृत्ति सूचिता। तारलिपि यदि तारलिपि वृत्ति अस्य विच्छेदः एवं क्रियते चेत् तारलिपि भवति ऊर्ध्वशून्यम्। यदि ओंकार लेखनावसलिप्यक्षरे एकम् उपरि एकः वृत्तिशुण्डं भवति द्वितीयः अधस्तात् भवति तृतीयः पृष्ठे भवति चतुर्थः उपरि भवति तो 1 2 3 उपरि चतुर्थः तस्य मध्ये बिन्दुः चतुर्थः और न चतुर्थः उपरि अर्धेन्दु तस्य मध्ये बिन्दुः नादश्च। तो एवं पंचतार तारस्य पंच वृत्तिभिः सूचिता इत्यपि अस्य अर्थः शक्यते। आकारे ब्रह्मग्रन्थिः उकारे विष्णुग्रन्थिः मकारे रुद्रग्रन्थिः अर्धेन्दौ ईश्वरग्रन्थिः नादे सदाशिवग्रन्थिः। ये यमं परधाम्नि ते तनु हे अम्ब परधाम्नि ये पंचतारलिपिभ्यः अतीताः ग्रन्थिपञ्चक विभेदनानन्तरं या प्रत्यगचेतनादिगमः भवति ते तनुः योनिपञ्चकमयी निराकृतिः। निराकृतिः अत्र आकृतिवर्ज्या या योनिपञ्चक पंचयोनि पंच तत्र पंचयोनि शिवस्य का भवति स्वातन्त्र्यशक्तिः सा एव स्वातन्त्र्यशक्तिः ज्ञानी चाक्रिया चित्परा इति रूपेण परिणमति और स्वातन्त्र्यशक्तिः परमेश्वरेण अविनाभावभूता। एवं योनिपञ्चकम् इभ्य एव जगज्जन्मादि हेतुत्वम् आसामेव शक्तीनां भवति। योनिपञ्चकमयी निराकृति तत्र आकृति अर्थात् तत्र मूर्तरूपं किमपि रक्तपीतादि रक्तपीत प्राणवैचित्र्यं तत्र न भाव्यते न भवति। येयम् अनुभवसिद्धा परधाम्नि शिवतत्त्वे निराकृतिः निराकारा विषयसम्पर्करहितत्वेन आकारविशेषशून्या ते तनुः चित्यात्मिका ज्ञाता सती ग्रन्थिपञ्चकम् शब्दस्पर्शरूपरसगन्धानां वासनापञ्चकम् इत्यपि इत्यस्य अर्थः क्रियते अनेन। ये अस्य टीकाकर्तुः विधानं किं वर्तते क्रमप्रकाशिका टीकाकार और अस्य नयनचपूरी टीकाकारेण जाने इससे कीदृशो अर्थः कृतः। भिद्यन्ते हृदयग्रन्थिः भिद्यते हृदयग्रन्थिश्छिद्यन्ते सर्वसंशयाः क्षीयन्ते चास्य कर्माणि तस्मिन् दृष्टे परावरेतु। अनुभवसिद्धाः भवन्ति ग्रन्थयः शब्दस्पर्शरूपरसगन्धा वासनात्मिका पंचग्रन्थयः। यदि अशब्दमस्पर्शमरूप नित्यमगन्धवच्च यत्तिति स्वात्मानं प्रत्यभिज्ञातुम् एभ्यः परः इन्द्रियेभ्यः परार्था अर्थेभ्यश्च परं मनः अर्थेभ्यः अर्थानां या वासना भवति तस्य विनाशिका तस्य विभेदिनी ग्रन्थपञ्चविभेदिनी। अत्र श्रुतौ ग्रन्थिपदेन वासनाभिप्रेता इति उपनिषद्भाष्यादौ व्याख्यातं। किञ्च पंचतारलिपिवृत्तिसूचिका पंच या तारा पंचसंख्याका या तारस्य प्रणवस्य लिपयः। तो अत्र एका ऋजुरेखा पंचमश्च बिन्दुः तासां वृत्तिः यत्र प्रणवे तेन सूचिता। तो ये शारदालिप्यक्षरे एकः दण्डः दीयते तस्य उपरि एकः अर्धचन्द्रं द्वितीयम् अर्धचन्द्रं तृतीयम् अर्धचन्द्रं तस्य उपरि दीयते तस्य मध्ये बिन्दुः दीयते। तद्भवति एकाक्षरः
उदात्त एकाक्षरः प्रणवः अथर्ववेदस्य। तो अत्र प्रणवस्य लिपयः यदि मकुटागमः यद्वा मृगेन्द्रागमादौ मकुटागमे एवं लिखितं तत्र पञ्चप्रकारः पञ्चप्रणवः पञ्चप्रणवः तत्र अकार पञ्चप्रणवस्य तत्र पृथगेव उल्लेखः वर्तते। त्रिस्स्त्रीरेखा ऋजुरेखा पञ्चमरेखा तासां वृत्तिर्यत्र प्रणवे तेन सूचिता ज्ञापिता तदभूता एतद् वै सत्यकामः परञ्च परं ब्रह्म यदयम् ओङ्कारः परब्रह्मपि ओङ्कारः अपरब्रह्मपि ओङ्कारः इति श्रुतेः सैव चितिरूपा ते तनो प्रणवस्य जपेन प्रणवस्य वाच्यवाचकयोरभेदात् प्रणवस्य वाचकः चितिरूपं भवति प्रत्यक्षचितिः तस्य अधिगमः भवति। प्रत्यक्षचितिः प्रत्यक्षचेतनं वाच्यं वाचकः प्रणवः वाच्यवाचकयोरविनाभावात् प्रणवस्याम्रेडनेन अर्थात् पंच अवयव प्रणवस्य अनुसंधानेन अर्थभावनया प्रत्यक्षचेतनाधिगमः भवति। तो यस्य प्रत्यक्षचेतनाधिगमः यस्य चैतन्यस्य अधिगमः भवति तदैव हे भगवति तव शरीरम् योनिपञ्चकमयी योनीनां जगदुपादानभूतानां पृथिव्यप्तेजो योनिपञ्चकमयी यत्र उपरि लिखितम् अनेन आद्यायाः और पराम्बिकायाः परा तत्र कस्मिन् ये अस्मिन् महानय प्रकाशे मंगला और अन्यत्र परात्रिशिकादौ परा इति पदेन व्याख्यायते अत्र पंचयोनिः एकसदृशं विद्यते पंचविधा योनि भवति योनिः तस्याभ्यन्तरे द्वितीयं त्रिकोणं तस्याभ्यन्तरे तृतीयं तदनन्तरे चतुर्थं तस्याभ्यन्तरे पंचमम् एवं पंचयोनि योनि पंचकमयी निराकृतिः तत्र आकृतिः पंचयोनिमयी पंचयोनि नाम पंच तत्र संकोच पंचकेभ्यः कंचुक पंचक नोदन संचित संवित प्रकाशिनीं परां कंचुक पंचकम किम योनि पंचकम तस्य विग्रह यंत्र विग्रह पूजा अर्चनादि समये नव योनिः नव त्रिकोणा पंच त्रिकोणात्मकं यंत्रं विलिख्यते तस्य मध्ये भगवती पंचोत्तीर्णा भगवती निराकृति तत्र आकृतिः केवलं रूप संबंधी भवति तो तत्र पंचभिः अतीता या भगवती सा भवति प्रत्यक्षिति रूपा सा एव भगवत्याः निराकृतिः निराकारः और निर्गुणं निर्गुणश्च भगवत्याः रूपं भवति एतस्मात् जायते अच्छा जगद योनीनां जगदुपादानभूतानाम् अस्य योनिपञ्चकमयी योनिः तत्र योनिः कारणनिर्देशे भी योनि शब्दः और मंत्रशास्त्र रीत्या तंत्रशास्त्र रीत्यापि योनिः नाम त्रिकोणम् पंचयोनि पंचत्रिकोणात्मकं भगवत्या विग्रह और अरु निरूपम निरूपम स्थूलं रूपं यद् कालकर्षण्याः रूपं भवति किं कूलङ्कषकपालाढ्यां शूलाङ्कुशकपालाढ्यां किं कूलाङ्कषकपालाढ्यां सृष्टिस्थिति अनाख्या कूलाङ्कुशकपालाढ्यां नौम्यहं कालकर्षिणी कालसंकर्षिणी दिव्याः मूर्तिकेन हस्तेन शूलं त्रिशूलम् अपरेण कपालं विधृत्य ये भगवत्याः मूर्तं रूपं भवति और तस्य सूक्ष्मं रूपं भवति योनिपञ्चकादपि एक योनि द्वितीयं तृतीयं चतुर्थ एकस्य अभ्यन्तरे अपरं त्रिकोणं लिखित्वा त्रिकोणमयं सूक्ष्मं विग्रहं भवति और पररूपं चिन्मयं रूपं निराकृतं रूपं निराकृतिरूपं भवति निराकृतिरूपः रूपं भवति भगवत्याः स्वसंविदाकारतया परमेश्वरस्य स्वप्रकाशात्मनः परमेश्वरस्य विमर्शात्मकं रूपं भवति निराकृतिः पृथिव्यप्तेजवायुवाकाशानां तन्मयी तद्रूपा उपादानोपादेय योः समानाधिकरण्यस्य मृद्घटस्वर्णकुण्डलम् इत्यादि लौकिक दर्शनाय चितेः पृथिव्यात् उपादानत्वात् योनिः इति पदम् अत्र
तृतीयं योनीति पदस्य प्रसिद्धो अर्थः उपादान योनिनिति कारणनिर्देशे कारणनिर्देशः पृथिव्यप्तेजो वायुवाकाशादीनाम् एव यो तस्माद् वा एतस्मात् आकाशात् आत्मना आकाशात् आकाशः सम्भूतः आकाशात् वायु वायुरग्नि अग्निरापः इत्यादि क्रमेण पञ्चानामेव क्रमः आपाततः आत्मनः एव भवति अत एव योनिनीति अनेन पृथिव्यादि पञ्चमहाभूतानां भूतपञ्चकस्य कारणत्वात् योनिः जगदुपादानभूतानां पृथिव्यप्तेजो वायु आकाशानां तन्मयी तद्रूपा उपादान उपादेययोः समानाधिकरण्यस्य अत्र उपादान अभिन्न निमित्त उपादानत्वात् यद्वा परिणामपक्षे समानाधिकरण्यस्य मृद्घटः सुवर्ण कुण्डलम् इत्यादो लोकेऽपि दर्शनः चिदेः पृथिव्यादि उपादानत्वं च श्रूयते एतस्मात् जायते प्राणो मनः सर्वेन्द्रियाणि च खं वायुर्ज्योतिरापश्च पृथिवी विश्वस्य धारिणी तव निराकारात् चितिरूपा तनुरेव सर्गे पृथिव्यादिरूपेण साकारा संजाता इति भावः किं तद् न यद् भवसि देवि शशाङ्कमौले तव चितिरूपा तनुरेव सर्गे पृथिव्यादिरूपं बिभर्ति तत्कथं बिभर्ति शक्तिशरीरमधिदैवतमन्तरात्मा ज्ञानं क्रियाकरणवासनजालमिच्छा ऐश्वर्यमायतन्मावरणानि च त्वं किं तन्न यद् भवति देवि शशाङ्कमौले तो सर्वं शिवः स्वयं निराकारः सन् एतान् रूपान् विभर्तुं न शक्नोति शक्त्यवच्छिन्नः शक्तिसम्पृक्तः शक्तिसमाश्रिष्टः शिवः एव एतान् रूपान् पृथिव्यादि साकाररूपेण रूपेण प्रथां प्राप्नोति योनिपञ्चकमयी इत्यादि स्वार्थे मयट प्रत्ययः योनिपञ्चकमयं तत्र योनिपञ्चकम् और अत्र मयट पृथिव्यादि रूपेण प्रसृतं यद् भवत्या रूपं तत्र स्वार्थे मयट तत् रूपेण प्रसृतं भवत्याः रूपं वर्तते तत् प्रकृतवचने मयड इत्यत्र मयड इति योगविभागः यतिः योगविभागो भाष्यादो न दृष्टः योगविभागः तत्सृष्ट्वा तदेवानुप्राविशत इत्यत्र रूपे अंतर्यामितया प्रविष्टः अत्र अस्मिन् अस्मिन् प्रक्रियायां योगविभागो भाष्यादो तत्र योगः अत्र किं भवति मयट प्रकृतवचनेऽपि तत्प्रकृतवचनेऽपि मयट प्रत्ययः अत्र सुसङ्गतः स्वार्थे मयट पञ्चकः योनिपञ्चकमयी तत्र योनिपञ्चकमयी इति मयट यस्यापि तत्रापि यन्त्रपक्षेऽपि संगतिः वर्तते और अत्र सृष्टिप्रक्रियायामपि सुसङ्गतम् न दृष्टत अदृष्टः तथा प्रयोगदर्शनाद् अभ्यूहनीयः प्रयोगदर्शनात् ऊहनीय योगविभागो भाष्यादो तत्र यद्यपि न वर्तते किन्तु प्रयोग एवम् अस्य प्रयोगः भवति अत एव एवमेव ऊहनीयः यत् अत्र प्रकृतवचनेऽपि मयट समीचीनं वर्तते साम्प्रतं कालीरूपायाः तस्याः संहारकर्तृत्वं नादरूपायाश्च तस्याः स्पर्शवर्णमयत्व पञ्चवर्गजैः पदवाक्यादिविस्तरजैः सर्गकर्तृकत्वं च मातर्दर्शयन् मातरं स्तौति स्पर्शवर्णमय पञ्चवर्गजैः स्पर्शवर्णमय पंचवर्गजैर् स्तरैर्जननि मुद्रिता त्वया विस्तरैर्जननि मुद्रिता त्वया व्यक्तिभेदरचना समन्ततो व्यक्तिभेदरचना समन्ततो व्यक्तिधाम सहिता जगन्मयी व्यक्तिधाम सहिता जगन्मयी स्पर्शवर्णमय वर्ग स्पर्शाः किं भवन्ति कादयो मावसाना स्पर्शाः तो येभ्यः पंचवर्गेभ्यः कजटतप पंचवर्गेभ्यः विस्तरैः त्वया मुद्रिता व्यक्तिभेदरचना समन्ततः मुद्रिता व्यक्तिधाम सहिता अत एव भवती जगन्मयी यदानीम् उच्यते सर्वरूपमयी देवी सर्वं देवीमयं जगत् अतोऽहं विश्वरूपां त्वां नमामि परमेश्वरीं तत्र विश्वम् इति अजानानः सर्वं नाम परतः गुञ्जा पुञ्जा घटपटादिकं यत्किमपि विद्यते तत्सर्वं भगवत्या एव रूपं वर्तते कथं
देवेंद्र महाभागा। किंतु पदवाक्यादिषु व्युत्पन्नः विश्वं षड्ज्ञास्वान्तरः। हाँ जी, पदवाक्यादिषु व्युत्पन्नः षट्त्रिंशत् तत्त्वात्मकं विश्वम् आर्ति सृष्टिः पंच तत्र अगजड़तापि वर्ण ऊष्माणः स्वर स्पर्श और अंतस्थ ऊष्माण यरलवादी शाब्दी सृष्टिम् उद्दिश्य एव भगवत्याः सर्वात्मकत्वं विश्वात्मकत्वम् इति जानाति। आज्ञास्वान्। तर्हि एव निरक्षर वित्रासः ये खण्डन खण्ड खाद्ये वर्तते श्रममाभागा निरक्षर वित्रासमेतत्। एवं है। ये अक्षर अक्षर अक्षरार्थे न व्युत्पन्नः तेषां स्वमनः कल्पितम् अन्येषां वा मनः कल्पितं विश्वप्रपञ्चं विश्वं तेभ्यः प्रमीयते। तद्रूपिणी भगवती न भवति। पदवाक्यादि विस्तरैः जगदस्तर्गसृत्वं च दर्शयन् स्तौति। चास्य व्याख्यानं श्वः विचारयिष्यामः। ओम नमो हम पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानंदरूपाय शिवाय परमात्मने। ओ कहो बच्चा, कहोगे। हे भगवन। ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घन स्वात्म परमार्थावभासिने। आचार चरण का इतना ठहर कहा